சுவாமி கூரத்தாழ்வான் அருளிச் செய்த தாட்டி பஞ்சகம். स्वादितरुणाय श्रीशैलेशदयापात्रं दीभक्त्यादिगुणार्णवविदीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं लक्ष्मीनाथसमारम्भां नाथयामुनमध्यमामस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां यो नित्यमच्युतपदां भुजयुग्मरुक्मं व्यामोहदस्तदितराणि तृणाय मेने अस्मद्गुरोर्भगवतोऽस्त्यैकसिन्धोः रामानुजस्य शरणौ शरणं प्रपद्ये मातापिता युवतयस्तनया विभूतिः सर्वं यदेव नियमेन मदन्वयानामाध्यस्य न कुलवतेर् वकुलाभिरामं श्रीमत्तदङ्घ्रियुगलं प्रणमामि मूर्धना भूतं सरश्च महदाह्वय भट्टनाद श्रीभक्तिसारकुलशेखरयोगिवाः भक्ताङ्घ्रिगेणुबरकार्यतीन्द्रमिश्रान् श्रीमत्पराङ्कुशमणिं प्रणतोऽस्मि नित्यम्। पाषण्डद्रिमषण्डदावदहनश्चार्वाकशैलाशनिः बौद्धध्वान्तनिराशवासरपतिर्जैनेभकण्ठीरवः मायावादिभुजङ्गभङ्गगरुडस्त्रैविध्यचूडामणिः श्रीरङ्गेश जयध्वजो विजयते रामानुजोऽयं मुनिः पाषण्डद्रिमषण्डदावदहनश्चार्वाकशैलाशनिः बौद्धध्वान्तनिराशवासरपतिर्जैनेभकण्ठीरवः मायावादिभुजङ्गभङ्गगरुडस्त्रैविध्यचूडामणिः श्रीरङ्गेश जयध्वजो विजयते रामानुजोऽयं मुनिः पाषण्डषण्डगिरिखण्डनवज्रदण्डाः प्रच्छन्नबौद्धमकरालयमन्तदण्डाः वेदान्तसारसुखदर्शनदीपदण्डाः रामानुजस्य विलसन्ति मुनेस्त्रिदण्डाः चारित्रोद्धारदण्डं चतुरनयपतालङ्क्रियाकेतुदण्डं सद्विद्यादीपदण्डं सकलकलिकताः संहृतेः कालदण्डं त्रय्यन्ताडम्बदण्डं त्रिभुवनविजयच्छत्रसौवर्णदण्डं धत्ते रामानुजार्यः प्रतिगतकशिरो वज्रदण्डं त्रिदण्डं त्रय्यामाङ्गल्यसूत्रं त्रियुगपदयुगारोहणालम्बसूत्रं सद्विद्यादीपसूत्रं सकलकलिकताः संहृतेः कालसूत्रं प्रज्ञासूत्रं बुधानां प्रशमदणमणः पद्मिनीनालसूत्रं रक्षासूत्रं मुनीनां जयति यतिपतेर्वक्षसि ब्रह्मसूत्रं पाषण्डसागरमहाबडवामुखाग्निः श्रीरङ्गराजचरणः भुजमूलदासः श्रीविष्णुलोकमणिमण्डप महार्गदायि रामानुजो विजयते यतिराजराजः पाषण्डसागरमहाबडवामुखाग्निः श्रीरङ्गराजचरणः भुजमूलदासः श्रीविष्णुलोकमणिमण्डप महार्गदायि रामानुजो विजयते यतिराजराजः।